प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 दृश्यश्रव्यतन्त्रमाध्यमेन विश्वभारती विश्वविद्यालयस्य दीक्षान्तसमारोहं सम्बोधयिष्यति। अवसरेऽस्मिन् विश्वभारतेः कुलाधिसचिवः केन्द्रीयशिक्षामन्त्री डॉ रमेश पोखरियाल निशंकः, केन्द्रीयशिक्षाराज्यमन्त्री संजय धोत्रे तत्रत्य कुलाधिपतिश्च समुपस्थिताः भविष्यन्ति। प्रधानमंत्री नरेंद्र मोदी अद्य सायं प्रायः 4:30 दृश्यश्रव्यतन्त्रमाध्यमेन केरले विद्युन्नगर क्षेत्रीय परियोजना समुद्घाटनं शिलान्यासं च विधास्यति। अवसरेऽस्मिन् तत्रत्य मुख्यमन्त्रिणा सह केन्द्रीय विद्युत् राज्यमन्त्री नवनवीकरणीय ऊर्जावास नगर प्रकरणेषु केन्द्रीय राज्यमन्त्री चापि समुपस्थास्यन्ति। प्रधानमंत्री नरेंद्र मोदी 10 प्रतिवेशि देशैः कोरोना प्रबंधन प्रकरणे चर्चा विहितवान्। सहयोगं च समेधेतुं नैका महत्वाधायिनो परामर्शाः दत्ताः। तेनोक्तं यत् 21 शताब्दः एशियायाः वर्तते चेत् दक्षिण एशिया हिन्द महासागरयोः देशानाम् एकतां विना सा न सिद्ध्यति। चिकित्सकादिसन्नद्धतायै विशिष्टप्रवेशानुमतिपत्र योजनायाः परामर्शः प्रदत्तः। देशे चतुष्कदलीय विदेशमन्त्रिभिः ह्यः अन्तर्जालमाध्यमेन चर्चा विहिता। भारत ऑस्ट्रेलिया जापान अमेरिका देशानां विदेशमन्त्रिस्तरीया तार्तिया वार्ता येयं समभवत्। अवसरेऽस्मिन् सर्वपक्षाः स्वतन्त्रं पारदर्शिनं समावेशिनं च हिन्द प्रशान्तक्षेत्रं संस्थापनाय समपद्यन्त। पश्चिमबंगालस्य यात्रायां गतेन केन्द्रीय गृहमन्त्रिणा अमितशाहेन कोलकातायां परिवर्तनयात्रायाः पञ्चमचरणं प्रारभ्यत। असौ जनसभां सम्बोधितवान्। अथ च तत्र तुष्टीकरण भ्रष्टाचार प्रकरणेषु ममता सर्वकारः तीक्ष्णबाणानुसन्धानमिव वाग्बाणप्रहारैः समाक्रान्तः। नासा संस्थायाः पर्सिवरेन्स रोवर मंगलग्रहस्य तले सफलतापूर्वकम् अवतरत्। प्रायः 7 मासेषु 2.74 कोटि किलोमीटर मानात्मिक यात्रान्ते रक्तिमग्रहे प्राप्तं पर्सिवरेन्स इति मंगलतले जीवनसंभावना गवेषणं विधास्यति। अभिवादये, अहमस्मि सत्यप्रिया। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 दृश्यश्रव्यतन्त्रमाध्यमेन विश्वभारती विश्वविद्यालयस्य दीक्षान्तसमारोहं सम्बोधयिष्यति। अवसरेऽस्मिन् विश्वभारतेः कुलाधिसचिवः पश्चिमबंगालस्य राज्यपालः जगदीप धनखडः, केन्द्रीय शिक्षामन्त्री डॉ रमेश पोखरियाल निशंकः, केन्द्रीय शिक्षा राज्यमन्त्री संजय धोत्रे तत्रत्य कुलाधिपतिश्च समुपस्थिताः भविष्यन्ति। समारोहे विद्यार्थिभ्यः 35,500 छात्रेभ्यः उपाधिपत्राणि प्रदास्यन्ते। देशस्य प्राचीनतम केन्द्रीय विश्वविद्यालयस्य अस्य विश्वभारती विश्वविद्यालयस्य स्थापना 1929 तमे गुरुदेव रवीन्द्रनाथ टैगोरेण कृता आसीत्। प्रधानमंत्री नरेंद्र मोदी अद्य सायं प्रायः 4:30 दृश्यश्रव्यतन्त्रमाध्यमेन केरले विद्युन्नगर क्षेत्रीय परियोजना समुद्घाटनं शिलान्यासं च विधास्यति। अवसरेऽस्मिन् तत्रत्य मुख्यमन्त्रिणा सह केन्द्रीय विद्युत् राज्यमन्त्री नवनवीकरणीय ऊर्जावास नगर प्रकरणेषु केन्द्रीय राज्यमन्त्री चापि समुपस्थास्यन्ते। अवसरेऽस्मिन् प्रधानमन्त्री तमिलनाडोः पुगलुरे, केरलस्य च त्रिशूरे 70-50 कोट्यात्मिकां विद्युत् सञ्चरण परियोजनाम् उद्घाटयिष्यति। तत्रैव राष्ट्रिय सौरोर्जा लक्ष्यान्तर्गतं विकसितायाः 50 मेगावाट् कासरगोड सौरोर्जा परियोजनां राष्ट्राय समर्पयिष्यति। अनेन सहैव प्रधानमन्त्री तिरुवनन्तपुरे 94 कोट्यात्मकस्य एकीकृत कमान नियन्त्रण केन्द्रस्य अथ च 27,470 कोट्यात्मिकायाः स्मार्ट् सडक् परियोजनायाः आधारशिलां संस्थापयिष्यति। प्रधानमन्त्री AMRUT लक्ष्यान्तर्गतस्य अरुविकारायां निर्मितस्य जलप्रशोधन संयन्त्रस्यापि उद्घाटनं विधास्यति। कोरोना महामारीकाले विश्वेन नैकाः शिक्षाः समधिगताः स्युः, यथा कः कस्य सुमित्रम् इति।
भारतेन अस्मिन् कालेऽपि वसुधैव कुटुम्बकम् इत्यैताः भावनाः सम्पूरयता स्वसूच्यौषधक्षमताद्वारा सूच्यौषधं प्रापय्य प्रतिवेशिदेशानां विस्तारितप्रतिवेशीनामपि सहयोगो विहितः। यः प्रधानमन्त्री नरेन्द्र मोदी 10 प्रतिवेशिदेशैः कोरोना प्रबन्धन प्रकरणे चर्चा विहितवान्। सहयोगं च समेधेतुं नैका महत्वाधायिनो परामर्शाः दत्ताः। तेनोक्तं यत् 21 शताब्दः एशियायाः वर्तते चेत् यदि दक्षिणैशिया हिन्दमहासागरयोः देशानाम् एकतां विना सा न सिद्ध्यते। प्रधानमन्त्री एशिया क्षेत्रे आपात् स्वास्थ्य स्थितिकाले चिकित्सक समुपचारिका सन्नद्धतायै विशिष्ट प्रवेशानुमतिपत्र योजनायाः परामर्शः प्रदत्तः। सममेव तेन प्रोक्तं यत् भारतसर्वकारद्वारा प्रवर्तित आयुष्मान भारत जनारोग्य योजनाः परिवेशिदेशेभ्यः सहयोगित्वेन सम्भवन्ति। Allow me to make some suggestions for your discussions today. Can we consider creating a special visa scheme for our doctors and nurses so that they can travel quickly within our region during health emergencies on the request of the receiving country? Can our civil aviation ministries coordinate a regional air ambulance agreement for medical contingencies? Can we create a regional platform for collating, compiling, and studying data about the effectiveness of COVID-19 vaccines among our population? Can we similarly create a regional network for promoting technology-driven epidemiology for preventing future pandemics? And beyond COVID-19, can we also share our successful public health policies and schemes? प्रधानमन्त्री नरेन्द्र मोदी विद्युत क्षेत्रे अर्थसंकल्पनपत्रीय प्रावधान प्रभावी कार्यान्वयने दृश्यश्रव्यात्मक संगोष्ठीं सम्बोधितवान्। तेनोदीरितं यत् आत्मनिर्भर भारताभियाने ऊर्कक्षेत्रस्य भूमिका महत्वाधायिनी वर्तते। सहैवोक्तं यत् सर्वकारः विद्युत क्षेत्रे रीच रीइन्फोर्स रिफॉर्म्स रिन्यूएबल्स अर्थात् साधिकरण समर्थन संशोधन सन्नवीनीकरणीयेषु ऊर्जायाश्चतुर्मन्त्रेषु कार्यं करोति। सर्वकारेण उपभोक्तृ उत्पादकयोः आवश्यकताः ध्यानावस्थिताः सन्ति। तेन प्रोक्तं यत् पीएम कुसुम योजना अन्नदातृन् पावरदाता अर्थात् ऊर्कदाता करोति। अनया योजनया सर्वकारलक्ष्यं कृषिक्षेत्रेभ्यः लघुविद्युत संयन्त्राणि संस्थाप्य 30 गीगावाट् सौर ऊर्जा क्षमता प्रापणमस्ति। सहैव तेन प्रोदीरितं यत् अधुना पर्यन्तं प्रायः 4 गीगावाट् ऊर्कक्षमता प्राप्ता अथ चाचिरादेव 5.2 गीगावाट् क्षमता तत्र संवर्धयिष्यते। जो एनर्जी सेक्टर को लेकर हमारी सरकार की अप्रोच हमेशा से बहुत होलिस्टिक रही है। जब 2014 में हमारी सरकार बनी तो पावर सेक्टर में क्या हो रहा था वो आप भली भांति जानते हैं। इससे जुड़ी डिस्ट्रीब्यूशन कंपनियों की क्या स्थिति थी, मैं मानता हूं कि उसका मुझे वर्णन करने की जरूरत नहीं है। हमने इस सेक्टर में उपभोक्ता और उद्यमी दोनों के हितों को ध्यान में रखते हुए नीतियां बनाने का और नीतियों में इंप्रूवमेंट करने का लगातार प्रयास किया है। असमाय गुरुवासरः ऐतिहासिकः दिवसः स्थितः। पूर्वोत्तरविकासस्य नवविकासाय प्रधानमन्त्री श्री नरेन्द्र मोदी दृश्यश्रव्यमाध्यमेन असमप्रदेशाय नैकाः परियोजनानामाधारशिला संस्थापितवान्। अमुना असमे ध्रुबरी फूलबाड़ी सेतोः आधारशिलया सह माजुली सेतोः निर्माणस्य भूमिपूजनमपि विहितम्। अवसरेऽस्मिन् अमुना अभिहितं यत् असमवासिनां प्राचीनयाचना अपि प्रारभन्त। कालीबाड़ी-घट्टेन जोरहाटं संयोक्तुमायोजक सेतुः सहस्राधिक परिवार जीवन रेखात्वेन भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणा स्कॉट मॉरिसन इत्यमुना दूरभाषेण समालपितवान्। एतद्विषयक सूचनां प्रददता
प्रधानमन्त्री नरेन्द्र मोदी ट्वीट सन्देशेनाह यत् स्वसुहृदा प्रधानमन्त्रिणा स्कॉट मॉरिसन इत्यनेन सह वार्ताः अभवन्। अस्मद्व्यापकसामरिकप्रतिभागित्वं प्रबलीकरणाय प्रतिबद्धता पुनराम्रेडिता। सामूहिकहितानां क्षेत्रीयप्रकरणेष्वपि चर्चाः व्याधीयन्त। इण्डो पैसिफिक इत्यत्र शान्तिसमृद्धिसुरक्षायै सहैव कार्यं विधातुं तत्पराः इति। प्रधानमन्त्री नरेन्द्र मोदी विद्यालय छात्रैः संवादविधानाय परीक्षा पे चर्चा लोकप्रियकार्यक्रमे प्रत्यक्षीभूतो भवति। तेभ्यश्च परीक्षा विचार मन्थनाद्युपायान् कथयति। अमुष्य कार्यक्रमस्य चतुर्थ संस्करणस्य आयोजनम् एतद्वर्षस्य मार्च मासे भविता। प्रधानमन्त्री नरेन्द्र मोदिनः प्रियतमकार्यक्रमोऽयं वर्षेऽस्मिन् कोरोनापत्कारणेन अन्तर्जालमाध्यमेन आयोजयिता। एतदर्थं mygov.in अन्तर्जालफलके गुरुवासरात् प्रारब्धस्य नामाङ्कनमङ्कनाय अन्तिमतिथिः मार्च मासस्य 14 दिनाङ्को वर्तते। नवम्याः 12शी कक्षापर्यन्तस्य विद्यालयीय छात्रेभ्यः प्रतियोगितेयमनावृत्ता यस्यां छात्राः तन्निर्धारितविषयसम्बन्धितोत्तरान् अथ चापि अधिकतम 500 प्रश्नं प्रधानमन्त्रिणे प्रेषयितुम् अर्हन्ति। प्रतियोगिता विजेतृणः प्रधानमन्त्रिणा सह परीक्षा पे चर्चा कार्यक्रमे अन्तर्जालमाध्यमेन सम्मिलिताः सम्भवितुं लब्धावसराः भविष्यन्ति। ध्यातव्यं यद् अस्मिन् लोकप्रियसंवादे छात्रैः सह तद् अभिभावकाः शिक्षकाश्चापि सम्मिलिताः भवितारः। प्रधानमन्त्री मोदी एतत् सन्दर्भे ट्वीट सन्देशमाध्यमेन प्राह यत् अस्मद्वीरपरीक्षायोधाः स्वपरीक्षाभ्यः अधुना सज्जिताः भवन्ति। परीक्षा पे चर्चा 2021 पुनरागतम्। एतत् क्रमिककार्यक्रमोऽयं पूर्णतया अन्तर्जालाश्रितम् आयोजयिष्यते। समस्तविश्वस्य च छात्रा अस्मिन् भागं ग्रहीतुं शक्नुवन्ति। आगम्यतां सस्मिताः सनिश्चिन्ताः। वयमस्यां परीक्षायां सम्मिलाम। तत्रैव अन्यस्मिन् ट्वीट सन्देशे तेन प्रोक्तं यत् सर्वेषां कथनकारणात् परीक्षा पे चर्चा 2021 कार्यक्रमे पितरः शिक्षकाश्चापि समुपस्थातारः। गम्भीरविषये चर्चयेयम् अद्भुता भवेत्। अहं स्वविद्यार्थिमित्राणि तदद्भुतपितॄन् परिश्रमी शिक्षकान् च बृहत्संख्यायां परीक्षा पे चर्चा 2021 इत्यत्र भागग्रहणाय आह्वानं करोमि। पश्चिमबंगालस्य यात्रायां गतेन केन्द्रीय गृहमन्त्रिणा अमितशाहेन कोलकातायां परिवर्तनयात्रायाः पञ्चमचरणं प्रारभ्यत। असौ जनसभायां सम्बोधितवान्। अथ च तत्र तुष्टीकरणभ्रष्टाचारप्रकरणेषु ममता सर्वकारः तीक्ष्णबाणानुसन्धानमिव वाग्बाणप्रहारैः समाक्रान्तः। तेनोक्तं यत् भाजपा सर्वकारे आगते भ्रष्टाचारिणः कारागारगामिनः मार्गप्रदर्शने जनसम्मर्दः। नारायणपुरग्रामे एकस्य शरणार्थिपरिवारस्य गेहे भोजनं कृतम्। केन्द्रीयमन्त्री प्रकाश जावडेकरः केरले आगामि विधानसभा निर्वाचनेषु भाजपादलस्य प्रदर्शने विश्वासोऽभिव्यक्तान्। असौ मेट्रोमैन उपाधिधारिणः श्रीधरणः भाजपादलेन संयुक्ते सति प्रशंसावचांसि कथितवान्। गुरुवासरे कोच्चि सम्प्राप्य दूरदर्शनेन वार्ताविधानावसरे तेनोदीरितं यत् तस्य अस्माभिः सम्बन्धितेन वयं लाभान्विताः भविष्यामः। केरले च भाजपा निर्वाचनसमरे क्रीडकत्वेन सम्पत्स्यते। Kochi has got extended metro and BJP has got India's metro man. So this time in elections BJP will not be a small party but a major player, and people of Kerala are changing their mind and will be voting for BJP. अष्टबारस्य विजेता नोवाक जोकोविच ऑस्ट्रेलियन ओपन इत्यस्याः क्रीडायाः निर्णयात्मकचक्रे सम्प्राप्तः। यः क्रीडिते पुरुष एकलस्य उपनिर्णायात्मक क्रीडायां प्रथमवारं क्रीडन्
असलान करातसेव इत्यसौ तेन पराजितः। जोकोविच 6-3, 6-4, 6-2 इत्येभिः विजयपरिणामं मापदण्डैः क्रीडेयं स्वाभिधनमती कृता। तत्रैव मेलबर्ने क्रीड्यमानास्याः क्रीडाया ऑस्ट्रेलियन ओपन 21-21 इत्यस्याः उपनिर्णयात्मकचक्रे जापानस्य नाओमी ओसाका इत्यनया सेरेना विलियम्स पराजिता, येन अथ च सा महिला एकलद्वन्द्वस्य निर्णयात्मकचक्रे प्राविशत्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।